श्री आदिनाथ भगवान की जय। आचार्य गुरुवर श्री विद्यासागर जी महाराज की जय। स्वयंभुवे नमस्तुभ्यमुत्पाद्यात्मानमात्मनि स्वात्मनैव तथोद्भूत वृत्तये चिन्त्यवृत्तये। नमस्ते जगतां पत्ये लक्ष्मी भर्त्रे नमोस्तुते। विदाम्बर नमस्तुभ्यं नमस्ते वदतां वर। कामशत्रुहणं देव मामनन्ति मनीषिणः। त्वामानमन् सुरेण्मौली भामालाभ्यर्चितक्रमं। ध्यानतृघणनिर्भिन्न घनघाती महातरुः। अनन्तभवसन्तान जयादासीदनन्तजित्। त्रैलोक्यनिर्जयावाप्त दुर्दर्पमतिदुर्जयं। मृत्युराजं विजित्यासीत् जिनमृत्युञ्जयो भवान्। विधूताशेषसंसार बन्धनो भव्यबान्धवः। त्रिपुरारिस्त्वमेवासि जन्ममृत्युचरान्तिकृत्। त्रिकालविषयाशेष तत्त्वभेदात्रिधोत्थितं। केवलाख्यं दधच्चक्षुस्त्रिनेत्रोऽसि त्वमीशितः। त्वामन्धकान्तकं प्राहुर्मोहान्धासुरमर्दनात्। अर्धन्ते नार्यो यस्मादर्धनारीश्वरोऽस्यतः। शिवः शिवपदाध्यासात् दुरितारी हरो हरः। शङ्करः कृतसंलोके शम्भवंस्त्वं भवन् सुखे। वृषभोऽसि जगज्येष्ठः पुरुः पुरुगुणोदयैः। नाभेयो नाभिसम्भूते ऋक्ष्वाकुकुलनन्दनः। त्वमेकः पुरुषस्कन्धस्त्वं ते लोकस्य लोचने। त्वं त्रिधा बुद्धसन्मार्गस्त्रिज्ञानधारकः। चतुः शरणमाङ्गल्यमूर्तिस्त्वं चतुरस्रधिः। पञ्चब्रह्मवयो देव पावनस्त्वं पुनीहि मां। स्वर्गावतारिणे तुभ्यं सत्यो जातात्मने नमः। जन्माभिषेकवामाय वामदेव नमोस्तुते। सन्निष्क्रान्तावघोराय पदं परममीयुषे। केवलज्ञानसंसिद्धा विशानाय नमोस्तुते। पुरस्तत्पुरुषत्वेन विमुक्तपदभाजिने। नमस्तत्पुरुषावस्थां भाविनीं तेद्य बिभ्रते। ज्ञानावरणनिर्हासान् नमस्ते नन्तचक्षुषे। दर्शनावरणोच्छेदान् नमस्ते विश्वदृश्वने। नमो दर्शनमोहघ्ने क्षायिकामलदृष्टये। नमश्चारित्रमोहघ्ने विरागाय महोजसे। नमस्ते नन्तवीर्याय नमोऽनन्तसुखात्मने। नमस्ते नन्तलोकाय लोकालोकविलोकिने। नमस्ते नन्तदानाय नमस्ते नन्तलब्धये। नमस्ते नन्तभोगाय नमो नन्तोपभोगिने। नमः परमयोगाय नमस्तुभ्यमयोनये। नमः परमपूताय नमस्ते परमर्षये। नमः परमविद्याय नमः परमतच्चिदे। नमः परमतत्त्वाय नमस्ते परमात्मने। नमः परमरूपाय नमः परमतेजसे। नमः परममार्गाय नमस्ते परमेष्ठिने। परमर्धिजुषे धाम्ने परमज्योतिषे नमः। नमः पारे तमः प्राप्त धाम्ने परतरात्मने। नमः क्षीणकलङ्काय क्षीणबन्ध नमोस्तुते। नमस्ते क्षीणमोहाय
क्षीणदोषाय ते नमः। नमः सुगतये तुभ्यं शोभनागतिमीयुषे। नमस्ते तीन्द्रियज्ञान सुखायानिन्द्रियात्मने। कायबन्धननिर्मोक्षादकायाय नमोऽस्तुते। नमस्तुभ्यमयोगाय योगिनामधियोगिने। अवेदाय नमस्तुभ्यमकषायाय ते नमः। नमः परमयोगीन्द्र वन्दिताङ्घ्रिद्वयाय ते। नमः परमविज्ञान नमः परमसंयम। नमः परमदृक्दृष्ट परमार्थाय ते नमः। नमस्तुभ्यमलेष्याय शुक्ललेष्यांशकस्पृशे। नमो भव्येतरावस्था व्यतीताय विमोक्षिणे। संज्ञसंज्ञिद्वयावस्था व्यतिरिक्तामलात्मने। नमस्ते वीतसंज्ञाय नमः क्षायिकदृष्टये। अनाहाराय तृप्ताय नमः परमभाजुषे। व्यतीताशेषदोषाय भवाब्धे पारमीयुषे। अजराय नमस्तुभ्यं नमस्ते वीतजन्मने। अमृत्यवे नमस्तुभ्यमचलायाक्षरात्मने। अलमास्ताङ्गुणस्तोत्र मनन्तास्तावका गुणाः। त्वान्नामस्मृतिमात्रेण पर्युपासिषामहे। एवं स्तुत्वा जिनं भक्त्या परमया सुधिः। पठेतष्टोत्तरं नाम्नां सहस्रं पापशान्ते। इति प्रस्तावना। प्रसिद्धाष्टसहस्रेत्थ लक्षणं त्वाङ्गिरां पतिं। नाम्नामष्टसहस्रेण तोष्टुमोऽभीष्टसिद्धये। श्रीमान् स्वयंभुर्वृषभः शम्भवः शम्भुरात्मभुः। स्वयं प्रभः प्रभुर्भोक्ता विश्वभूरपुनर्भवः। विश्वात्मा विश्वलोकेशो विश्वतश्चक्षुरक्षरः। विश्वविद् विश्वविद्येशो विश्वयोनिरनश्वरः। विश्वदृष्ट्वा विभुर्धाता विश्वेशो विश्वलोचनः। विश्वव्यापी विधिर्वेदः शाश्वतो विश्वतोमुखः। विश्वकर्मा जगच्चेष्टो विश्वमूर्तिर्जिनेश्वरः। विश्वदृक् विश्वभूतेषु विश्वज्योतिरनीश्वरः। जिनो जिष्णुरमेयात्मा विश्वरीशो जगत्पतिः। अनन्तजिदचिन्त्यात्मा भव्यबन्धुरबन्धनः। युगादिपुरुषो ब्रह्मा पञ्चब्रह्ममयः शिवः। परः परतरः सूक्ष्मः परमेष्ठी सनातनः। स्वयं ज्योतिरजो जन्मा ब्रह्मयोनिरयोनिजः। मोहारिविजयी जेता धर्मचक्रीदयाध्वजः। प्रशान्तारीरनन्तात्मा योगी योगीश्वरार्चितः। ब्रह्मविद् ब्रह्मतत्त्वज्ञो ब्रह्मोद्या विद्यतीश्वरः। शुद्धो बुद्धः प्रबुद्धात्मा सिद्धार्थः सिद्धशासनः। सिद्धः सिद्धान्तविध्येयः सिद्धसाध्यो जगद्धितः। सहिष्णुरच्युतोऽनन्तः प्रभविष्णुर्भवोद्भवः। प्रभुष्णुरजरोजर्यो भ्राजिष्णुरधीश्वरो व्ययः। विभावसोरसम्भूष्णुः स्वयं भूष्णुः पुरातनः। परमात्मा परञ्ज्योतिस्त्रिजगत्परमेश्वरः। इति श्रीमदादिशतं नामधारी जिनेन्द्रेभ्यो नमो नमः। दिव्यभाषापतिर्दिव्यः पूतवाक्पूतशासनः। पूतात्मा परमज्योतिर्
धर्माध्यक्षोदमीश्वरः श्रीपतिर्भगवान् नरहन् नरचा विरचाः शुचिः तीर्थकृत् केवलीशानः पूजार्हः स्नातकोमलः अनन्तदीप्तिर्ज्ञानात्मा स्वयं बुद्धः प्रजापतिः मुक्तः शक्तो निराबाधो निष्कलो भुवनेश्वरः निरञ्जनो जगज्ज्योतिर्निरुक्तोक्तिर्निरामयः अचलस्थितिरक्षोभ्यः कूटस्थः स्थाणुरक्षयः अग्रणिर्ग्रामणिर्नेता प्रणेता न्यायशास्त्रिकृत् शास्ता धर्मपतिर्धर्म्यो धर्मात्मा धर्मतीर्थकृत् वृषध्वजो वृषाधीशो वृषकेतुर्वृषायुधः वृषो वृषपतिर्भर्ता वृषभाङ्को वृषोद्भवः हिरण्यनाभिर्भूतात्मा भूतभृद्भूतभावनः प्रभवो विभवो भास्वान् भवो भावो भवान्तकः हिरण्यगर्भः श्रीगर्भः प्रभूत विभवोद्भवः स्वयं प्रभुः प्रभूतात्मा भूतनाथो जगत्प्रभुः सर्वादिः सर्वदृक्सार्वः सर्वज्ञः सर्वदर्शनः सर्वात्मा सर्वलोकेशः सर्ववित् सर्वलोकजित् सुगतिः सुश्रुतः सुश्रुत् सुवाक् सूरिर्बहुश्रुतः विश्रुतो विश्वतः पादो विश्वशीर्षः शुचिश्रवः सहस्रशीर्षः क्षेत्रज्ञः सहस्राक्षः सहस्रपात् भूतभव्यभवद्भर्ता विश्वविद्या महेश्वरः इति श्रीदिव्यादिशतं नामधारी जिनेन्द्रेभ्यो नमो नमः। स्थविष्ठः स्थविरो ज्येष्ठः पृष्ठः प्रेष्ठो वरिष्ठधिः स्थिष्ठो गरिष्ठो बंहिष्ठः श्रेष्ठो निष्ठो गरिष्ठगिः विश्वभृत् विश्वसृट् विश्वेत् विश्वभुक् विश्वनायकः विश्वाशिर्विश्वरूपात्मा विश्वजित् विजितान्तकः विभुवो विभयो वीरो विशोको विजरोचरन् विरागो विरतो संगो विविक्तो वीतमत्सरः विनेयजनता बन्धुर्विलीनाशेषकल्मषः वियोगो योगविद्विद्वान् विधाता सुविधिः सुधिः शान्तिभाक् पृथिवीमूर्तिः शान्तिभाक् सलिलात्मकः वायुमूर्तिरसङ्गात्मा वहनीमूर्तिरधर्मधृक् सुयज्वायजमानात्मा सुत्वा सूत्रामपूजितः ऋत्विक् यज्ञपतिर्यज्ञो यज्ञाङ्गममृतं हविः व्योममूर्तिरमूर्तात्मा निर्लेपो निर्मलोचलः सोममूर्तिः सुसौम्यात्मा सूर्यमूर्तिर्महाप्रभः मन्त्रविन्मन्त्रकृन्मन्त्री मन्त्रमूर्तिरनन्तकः स्वतन्त्रस्तन्त्रकृत्स्वान्तः कृतान्तान्तः कृतान्तकृत् कृतीकृतार्थः सत्कृत्यः कृतकृत्यः कृतक्रतुः नित्यो मृत्युञ्जयो मृत्युरमृतात्मामृतोद्भवः ब्रह्मनिष्ठः परं ब्रह्म ब्रह्मात्मा ब्रह्मसम्भवः महाब्रह्मपतिर्ब्रह्मेत् महाब्रह्म परेश्वरः सुप्रसन्नः प्रसन्नात्मा ज्ञानधर्मदमप्रभुः प्रशमात्मा प्रशान्तात्मा पुराणपुरुषोत्तमः इति स्थविष्ठादिशतं नामधारी जिनेन्द्रेभ्यो नमो नमः। महाशोकध्वजो शोकः कः स्रष्टा पद्मविष्टरः पद्मेशः पद्मसम्भूतिः पद्मनाभिरनुत्तरः पद्मयोनिर्जगद्योनि ऋत्यः स्तुत्यः स्तुतीश्वरः स्तवनार्हो ऋषिकेशो
जितजेयः कृतक्रियः गणाधिपो गणज्येष्ठो गण्यः पुण्यो गणाग्रणिः गुणाकरो गुणाम्भोधिर्गुणज्ञो गुणनायकः गुणादरी गुणोच्छेदी निर्गुणः पुण्यगीर्गुणः शरण्यः पुण्यवाक्पूतो वरेण्यः पुण्यनायकः अगण्यः पुण्यधीर्गुण्यः पुण्यकृत् पुण्यशासनः धर्माय रामो गुणग्रामः पुण्या पुण्यनिरोधकः पापापेतो विपापात्मा विपाप्मा वीतकल्मषः निर्द्वन्द्वो निर्मदः शान्तो निर्मोहो निरुपद्रवः निर्निमेषो निराहारो निष्क्रियो निरुपप्लवः निष्कलङ्को निरस्तैना निर्धूतागा निराश्रवः विशालो विपुलज्योति रतुलो चिन्त्यवैभवः सुसंवृतः सुगुप्तात्मा सुहृत् सुनयतत्त्ववित् एकवेद्यो महावेद्यो मुनिः परिवृढः पतिः धीशो विद्यानिधिः साक्षी विनेता विहतान्तकः पिता पितामहः पाता पवित्रः पावनो गतिः त्राताभिषग्वरो वर्यो वरदः परमः पुमान् कविः पुराणपुरुषो वर्षीयान् वृषभः पुरुः प्रतिष्ठा प्रसवो हेतुर्भुवनैकपितामहः इति श्रीमहाशोकध्वजादिशतं नामधारी जिनेन्द्रेभ्यो नमो नमः। श्रीवृक्षलक्षणः लक्ष्णो लक्षण्यः शुभलक्षणः निरक्षः पुण्डरीकाक्षः पुष्कलः पुष्करेक्षणः सिद्धिदः सिद्धसङ्कल्पः सिद्धात्मा सिद्धसाधनः बुद्धबोध्यो महाबोधिर्वर्धमानो महर्धिकः वेदाङ्गो वेदविद्वेद्यो जातरूपो वेदाम्बरः वेदवेद्यः स्वसंवेद्यो विवेदो वदताम्बरः अनादिनिधनो व्यक्तो व्यक्तवाक् व्यक्तशासनः युगादिकृत् युगाधारो युगादिर्जगदादिजः अतीन्द्रोतीन्द्रियोऽधीन्द्रो महेन्द्रोतीन्द्रियार्थदृक् अनीन्द्रियोऽहमीन्द्रार्च्यो महेन्द्रमहितो महान् उद्भवः कारणं कर्ता पारिगो भवतारिकः अगाह्यो गहनं गुह्यं परार्घ्यः परमेश्वरः अनन्तर्धीरमेयर्धि प्रचिन्त्यर्धिः समग्रधिः प्राग्र्यः प्राग्रहरोऽभ्यग्रः प्रत्यग्रोऽग्र्योऽग्रिमोऽग्रजः महातपा महातेजा महोदर्को महोदयः महायशा महाधामा महासत्त्वो महाधृतिः महाधैर्यो महावीर्यो महासम्पन्महाबलः महाशक्तिर्महाज्योतिर्महाभूतिर्महाद्युतिः महामतिर्महानीतिर्महाक्षान्तिर्महादमः महाप्राज्ञो महाभागो महानन्दो महाकविः महाकीर्तिर्महाकान्तिर्महावपुः महादानो महाज्ञानो महायोगो महागुणः महामहपतिः प्राप्त महाकल्याणपञ्चकः महाप्रभुर्महाप्रातिहार्याधीशो महेश्वरः इति श्रीवृक्षादिशतं नामधारी जिनेन्द्रेभ्यो नमो नमः। महामुनिर्महामौनी महाध्यानी महादमः महाक्षमो महाशीलो महायज्ञो महामखः महाव्रतपतिर्मह्यो महाकान्तिधरोऽधिपः महामैत्री महामेयो महोपायो महोमयः
महाकारुणिको मन्ता महामन्त्रो महायतिः महानादो महाघोषो महेज्यो महसाम्पतिः महाधरधरो धूर्यो महोदार्यो महिष्ठवाक् महात्मा महसान्धाम महर्षिर्महितोदयः महाक्लेशाङ्कुशः शूरो महाभूतपतिर्गुरुः महापराक्रमोऽनन्तो महाक्रोधरिपुर्वशी महाभावाब्धिसन्तारिर्महामोहाद्रिसूदनः महागुणाकरः क्षान्तो महायोगीश्वरः शमी महाध्यानपतिर्ध्याता महाधर्मा महाव्रतः महाकर्मारिहात्मज्ञो महादेवो महेशिताम् सर्वक्लेशापहः साधुः सर्वदोषहरो हरः असङ्ख्येयो प्रमेयात्मा क्षमात्मा प्रशमाकरः सर्वयोगीश्वरो चिन्त्यः श्रुतात्मा विष्टरश्रवः दान्तात्मा दमतीर्थेषु योगात्मा ज्ञानसर्वगः प्रधानमात्मा प्रकृतिः परमः परमोदयः प्रक्षीणबन्धः कामारिः क्षेमकृत् क्षेमशासनः प्रणवः प्रणयः प्राणः प्राणदः प्रणतेश्वरः प्रमाणं प्रणिधिर्दक्षो दक्षिणोद्धर्युरध्वरः आनन्दो नन्दनो नन्दो वन्द्यो निन्द्योऽभिनन्दनः कामः कामदः काम्यः कामधेनुररिञ्जयः इति श्रीमहामुन्यादिशतं नामधारी जिनेन्द्रेभ्यो नमो नमः। असंस्कृतसु संस्कारः प्राकृतो वैकृतान्तकृत् अन्तकृत्कान्तगुहुकान्तश्चिन्तामणिरभीष्टदः अजितोजितकामारी रमितोमितशासनः जितक्रोधो जितामित्रो जितक्लेशो जितान्तकः जिनेन्द्रः परमानन्दो मुनीन्द्रो दुन्दुभिस्वनः महेन्द्रवन्द्यो योगीन्द्रो यतीन्द्रो नाभिनन्दनः नाभेयो नाभिजो जातः सुव्रतो मनुरुत्तमः अभेद्यो नत्ययो नाश्वा नधिकोऽधिगुरुः सुगिः सुमेधा विक्रमी स्वामी दुराधर्षो निरुत्सुकः विशिष्टः शिष्टभुक्शिष्टः प्रत्ययः कामनो नघः क्षेमी क्षेमङ्करो क्षय्यः क्षेमधर्मपतिः क्षमिः अग्राह्यो ज्ञाननिग्राह्यो ध्यानगम्यो निरुत्तरः सुकृती धातुरित्यार्हः सुनयश्चतुराननः श्रीनिवासश्चतुर्वक्त्रश्चतुरास्यश्चतुर्मुखः सत्यात्मा सत्यविज्ञानः सत्यवाक् सत्यशासनः सत्याशिः सत्यसन्धानः सत्यः सत्यपरायणः स्थेयान् स्थवीयान् नेदीयान् दवीयान् दूरदर्शनः अणोरणीयान् अनणोर्गुरुराद्यो गरीयसाम् सदा योगः सदा भोगः सदा तृप्तः सदा शिवः सदा गतिः सदा सौख्यः सदा विद्यः सदोदयः सुघोषः सुमुखः सौम्यः सुखदः सुहितः सुहृत् सुगुप्तो गुप्तिभृत् गोप्ता लोकाध्यक्षोदमीश्वरः इति श्री असंस्कृतादिशतं नामधारी जिनेन्द्रेभ्यो नमो नमः। बृहन् बृहस्पतिर्वाग्मी वाचस्पतिरुदारधिः मनीषी धीषणो धीमान् क्षेमो शीशो गिराम्पतिः नैकरूपो नयोत्तुङ्गो नैकात्मा नैकधर्मकृत् अविज्ञेयो प्रतर्क्यात्मा कृतज्ञः कृतलक्षणः ज्ञानगर्भो दयागर्भो रत्नगर्भः प्रभास्वरः पद्मगर्भो जगद्गर्भो
हेमगर्भः सुदर्शनः लक्ष्मीवांस्त्रिदशाध्यक्षो दृढीयानिनैषितां मनोहारो मनोज्ञाङ्गो धीरो गम्भीरशासनः धर्मयूपोदयायागो धर्मनेमिर्मुनीश्वरः धर्मचक्रायुधो देवः कर्महा धर्मघोषणः अमोघवागमोघाज्ञो निर्मलो मोघशासनः स्वरूपः सुभगस्त्यागी समयज्ञः समाहितः सुस्थितः स्वास्थ्यभाक्स्वस्थो नीरजस्को निरुद्धवः अलेपो निष्कलङ्कात्मा वीतरागो गतस्पृहः वशीन्द्रियो विमुक्तात्मा निसपत्नो जितेन्द्रियः प्रशान्तोऽनन्तधामर्षिर्मङ्गलं मलहानघः अनिद्रगुपमा भूतो दिष्टिर्दैवमगोचरः अमूर्तो मूर्तिमानेको नैको नानैकतत्त्वदृक् अध्यात्मगम्यो गम्यात्मा योगविद्योगिवन्दितः सर्वत्र गः सदा भावी त्रिकालविषयार्थदृक् शङ्करः संवदोदान्तो दमीक्षान्तिपरायणः अधिपः परमानन्दः परात्मज्ञः परात्परः त्रिजगद्वल्लभोऽभ्यर्च्यस्त्रिजगन्मङ्गलोदयः त्रिजगत्पतिपूज्याङ्घ्रिस्त्रिलोकाग्रशिखामणिः इति श्रीबृहदादिशतं नामधारी जिनेन्द्रेभ्यो नमो नमः। त्रिकालदर्शी लोकेशो लोकधाता दृढव्रतः सर्वलोकातिगः पूज्यः सर्वलोकैकसारथिः पुराणः पुरुषः पूर्वः कृतपूर्वाङ्गविस्तरः आदिदेवः पुराणाद्यः पुरुदेवोऽधिदेवता युगमुख्यो युगज्येष्ठो युगादिस्थितिदेशकः कल्याणवर्णः कल्याणः कल्यः कल्याणलक्षणः कल्याणप्रकृतिर्दीप्त कल्याणात्मा विकल्मषः विकलङ्कः कलातीतः कलिलग्नः कलाधरः देवदेवो जगन्नाथो जगद्बन्धुर्जगद्विभुः जगद्धितैषीलोकज्ञः सर्वगो जगदग्रजः चराचरगुरुर्गोप्यो गूढात्मा गूढगोचरः सद्यो जातः प्रकाशात्मा ज्वलज्ज्वलनसप्रभः आदित्यवर्णो भरमाभः सुप्रभः कनकप्रभः सुवर्णवर्णो रुक्माभः सूर्यकोटिसमप्रभः तपनीयनिभस्तुङ्गो बालार्काभो नलप्रभः सन्ध्याभ्रबभ्रूर्हेमाभस्तप्तचामीकरच्छविः निष्टप्तकनकच्छायः कनककाञ्चनसन्निभः हिरण्यवर्णः स्वर्णाभः शातकुम्भनिभप्रभः द्युम्नाभोजातरूपाभस्तप्तजाम्बूनदद्युतिः सुधौतकलधौतश्रीः प्रदीप्तो हाटकद्युतिः शिष्टेष्टः पुष्टिदः पुष्टः स्पष्टः स्पष्टाक्षरः क्षमः शत्रुघ्नो प्रतिघोमोघः प्रशास्ता शासिता स्वभुः शान्तिनिष्ठो मुनिज्येष्ठः शिवतातिः शिवप्रदः शान्तिदः शान्तिकृच्छान्तिः कान्तिमान् कामितप्रदः श्रेयो निधिरधिष्ठानमप्रतिष्ठः प्रतिष्ठितः सुस्थिरः स्थावरः स्थाणुः प्रथीयान् प्रथितः प्रथुः इति श्री त्रिकालदर्श्यादिशतं नामधारी जिनेन्द्रेभ्यो नमो नमः। दिग्वासावातरशनो निर्ग्रन्थेशो निरम्बरः निष्किञ्चनो निराशंसो ज्ञानचक्षुरमुमुहः
तेजो राशिरनन्तौजा ज्ञानाब्धिः शीलसागरः तेजोमयोमितज्ज्योतिर्ज्योतिर्मूर्तिस्तमोपहः जगच्चूडामणिर्दीप्तः संवान् विघ्नविनायकः कलिघ्नः कर्मशत्रुघ्नो लोकालोकप्रकाशकः अनिद्रालुरतन्द्रालुर्जागरूकः प्रमामयः लक्ष्मीपतिर्जगज्ज्योतिर्धर्मराजः प्रजाहितः मुमुक्षुर्बन्धमोक्षज्ञो जिताक्षो जितमन्मथः प्रशान्तरसशैलूषो भव्यपेटकनायकः मूलकर्ताखिलज्योतिर्मलघ्नो मूलकारणः आप्तो वागीश्वरः श्रायसोक्तिर्निरुक्तवाक् प्रवक्ता वचसामीशो मारजिद्विषभाववित् सुतनुस्तनुनिर्मुक्तः सुगतो हतदुर्नयः श्रीशः श्रीश्रितपादाब्जो वीतभीरभयङ्करः उत्सन्नदोषो निर्विघ्नो निश्चलो लोकवत्सलः लोकोत्तरो लोकपतिर्लोकचक्षुरपारधिः धीरधिर्बुद्धसन्मार्गः शुद्धसुनृतपूतवाक् प्रज्ञापारमितः प्राज्ञो यतिर्नियमितेन्द्रियः भदन्तो भद्रकृद्भद्रः कल्पवृक्षो वरप्रदः समुन्मूलितकर्मारिः कर्म काष्ठासु सूक्ष्मणिः कर्मण्यः कर्मठः प्रांशुर्हेयादेयविचक्षणः अनन्तशक्तिरच्छेद्यस्त्रिपुरारिस्त्रिलोचनः त्रिनेत्रस्त्र्यम्बकस्त्र्यक्षः केवलज्ञानवीक्षणः समन्तभद्रः शान्तारिर्धर्माचार्यो दयानिधिः सूक्ष्मदर्शी जितानङ्ग कृपालुर्धर्मदेशकः शुभंयुः सुखसाद्भूतः पुण्यराशिरनामयः धर्मपालो जगत्पालो धर्मसाम्राज्यनायकः इति श्रीदिक्वासादि अष्टोत्तरशतनामधारी जिनेन्द्रेभ्यो नमो नमः। धाम्नां पते तवामूनि नामान्यागमकोविदैः समुच्चितान्यनोध्यायन् पुमान् पूतस्मृतिर्भवेत् गोचरोऽपि गिरामासां कमवाग्गोचरो मतः स्तोता तथाप्यसन्दिग्धं त्वत्तोऽभीष्टफलं भजेत् त्वमतोऽसि जगद्बन्धुस्त्वमतोऽसि जगद्भिषक् त्वमतोऽसि जगद्धाता त्वमतोऽसि जगद्धितः त्वमेकं जगतां ज्योतिस्त्वं द्विरूपोपयोगभाक् त्वं त्रिरूपैकमुक्त्यङ्गः सोत्थानन्तचतुष्टयः त्वं पञ्चब्रह्मतत्त्वात्मा पञ्चकल्याणनायकः षट्भेदभावतत्त्वज्ञस्त्वं सप्तनयसङ्ग्रहः दिव्याष्टगुणमूर्तिस्त्वं नवकेवललब्धिकः दशावतारनिर्धार्यो मां पाहि परमेश्वर युष्मन्नामावलिद्रब्ध विलसत्स्तोत्रमालया भवन्तं वरिवस्यामः प्रसीदानुग्रहाणनः इदं स्तोत्रमनुस्मृत्य पूतो भवति भक्तिकः यः सम्पाठं पठत्येनं स स्यात् कल्याणभाजनं ततः सदेदं पुण्यार्थी पुमान् पठतु पुण्यधिः पौरुहूतिं श्रियं प्राप्तुं परमामभिलाषुकः स्तुत्वेति मघवादेवं चराचरजगद्गुरुं ततस्तीर्थविहारस्य व्यथात् प्रस्तावनामिमां स्तुतिः पुण्यगुणोत्कीर्तिः स्तोता भव्यः प्रसन्नधिः निष्ठितार्थो भवान् स्तुत्यः फलं नैश्रेयसं सुखं यस्तुत्यो जगतान्त्रयस्य न पुनः
स्तोता स्वयं कस्यचित् ध्येयो योगिजनस्य यश्च नितरां ध्याता स्वयं कस्यचित् यो नेन्द्रिन्नयते नमस्कृतिमलं नन्तव्यपक्षेक्षणः स श्रीमान् जगतान्त्रयस्य च गुरुर्देवः पुरुः पावनः तन्देवं त्रिदशाधिपार्चितपदं घातिक्षयानन्तरं प्रोत्थानन्तचतुष्टयञ्जिनमिमं भव्याब्जिनीनामिनं मानस्तम्भविलोकनानतजगन् मान्यन्त्रिलोकीपतिं प्राप्ता चिन्त्य बहिर्विभूतिमनघं भक्त्या प्रवन्दामहे भक्त्या प्रवन्दामहे भक्त्या प्रवन्दामहे इति श्री भगवद्जन सहस्रनाम स्तोत्रम्।